अथ इन्द्रियानुग्रहस्थलम् दर्शनात् परकायस्य दर्शनात् परकायस्य करणानां विवेकतः कर्णानाम् विवेकतः इन्द्रियानुग्रह प्रोक्तः सर्वेषां तत्त्ववेदिभिः सर्वेषां तत्त्ववेदिभिः इन्द्रियाणाम् सति सङ्गमे रागो वा जायते द्वेषः रागो वा जायते द्वेषः तव योगी परिवर्जयेत् तव योगी परिवर्जयेत् इन्द्रियाणां बहिर्वृत्तिः इन्द्रियाणां बहिर्वृत्तिः प्रपञ्चस्य प्रकाशिनी प्रपञ्चस्य प्रकाशिनि अन्तःशिवे समावेश अन्तःशिवे समावेशो निष्प्रपञ्चस्य कारणम् निष्प्रपञ्चस्य कारणम् क्षणमन्तः शिवम् पश्यन् क्षणमन्तः शिवम् पश्यन् केवलेनैव चेतसा केवलेनैव चेतसा बाह्यार्थानामनुभवम् बाह्यार्थानामनुभवम् क्षणम् कुर्वन् दृगादिभिः क्षणम् कुर्वन् दृगादिभिः सर्वेन्द्रियनिरोढोऽपि सर्वेन्द्रियनिरूढोऽपि सर्वेन्द्रियभिहीनवान् सर्व शिवाहितमना योगी शिवाहितमनायोगी शिवं पश्यति न शिवं पश्यति ना न जरामरणं नास्ति नजरामरणम् न पिपासा न चक्षुधा न पिपासा न चक्षुधा शिवा हितेन्द्रियस्यास्य शिवा हितेन्द्रियस्यास्य निर्माणस्य महात्मनः निर्माणस्य महात्मनः मनो यत्र प्रवर्तेत मनो यत्र प्रवर्तेत तत्र सर्वेन्द्रियस्थितिः तत्र सर्वेन्द्रियस्थितिः शिवे मनसि सम्लीने शिवे मनसि सम्लीने क्वचेन्द्रियविचारणा क्वचेन्द्रियविचारणा यद्यत्पश्यन्द्रुशायोगी यद्यत्पश्यन्द्रुशायोगी मनसा चिन्तयत्यपि मनसा चिन्तयत्यपि तत् तत्सर्वं शिवाकारं शिवाकारम् तत्तत् सर्वं शिवाकारम् संविद्रूपम् प्रकाशते संविद्रूपं प्रकाशते करणैः सहितं प्राणं करणैः सहितं प्राणम् मनस्याधाय संयमी मनस्याधाय संयमी योजयेत्स शिवः साक्षात् योजयेत्स शिवः साक्षात् यत्र नास्ति जगद्भ्रमः यत्र नास्ति जगद्भ्रमः सर्वेन्द्रियप्रवृत्त्या च सर्वेन्द्रियप्रवृत्त्या च बहिरन्तः शिवं यजन् बहिरन्तः शिवं यजन् स्वच्छन्दचारी सर्वत्र स्वच्छन्दचारी सर्वत्र सुखी भवति संयमी सुखी भवति संयमी इन्द्रियानुग्रहस्थलम्